ಓಂ ಶ್ರೀ ಶ್ರೀಮಾತ್ರೇ ನಮಃ ಶ್ರೀ ಅನ್ನಪೂರ್ಣ ಅಮ್ಮವಾರಿ ಯೊಕ್ಕ ಅಷ್ಟೋತ್ತರ ಶತನಾಮಾವಳಿ ಓಂ ಅನ್ನಪೂರ್ಣಾ ನಮಃ ಓಂ ನಮಃ ಓಂ ದೇವ್ಯೈ ನಮಃ ಓಂ ಭೀಮಾಯೈ ನಮಃ ಓಂ ಪುಷ್ಯೈ ನಮಃ ಓಂ ಸರಸ್ವತ್ಯೈ ನಮಃ ಓಂ ಸರ್ವಜ್ಞಾಯೈ ನಮಃ ಓಂ ಪಾರ್ವತ್ಯೈ ನಮಃ ಓಂ ದುರ್ಗಾಯೈ ನಮಃ ॐ शर्वाण्यै नमः ॐ शिववल्लभायै नमः ॐ वेदवेद्यायै नमः ॐ महाविद्यायै नमः ॐ विद्यादात्र्यय नमः ॐ विशारदायै नमः ॐ कुमार्यै नमः ॐ त्रिपुरायै नमः ॐ बालायै नमः ॐ लक्ष्मै नमः ॐ श्रियै नमः ॐ भयहारिण्यै नमः ॐ भवान्यै नमः ओम विष्णु जनन्यै नमः ओम ब्रह्मादि जनन्यै नमः ओम गणेश जनन्यै नमः ओम शक्त्यै नमः ओम कुमार जनन्यै नमः ओम शुभायै नमः ओम भोग प्रदायै नमः ओम भगवत्यै नमः ओम भक्ताभीष्ट प्रदायिन्यै नमः ओम भव रोग हरायै नमः ओम भव्यायै नमः ओम शुभ्रायै नमः ओम पर मंगाय नम ओं भवान्न्यम ओम चंचलाय नम ओम गौर्य नम ओं चारुचंद्रकलाधराय नम ओम विशालाख्य नम ओम विश्वमात्रेय नम ओम विश्ववध्याय नम ॐ विलासिन्यै नमः ॐ आर्यायै नमः ॐ कल्याणनिलयायै नमः ॐ रुद्रान्यै नमः ॐ कमलासनायै नमः ॐ शुभप्रदायै नमः ॐ शुभयै नमः ॐ अनन्तायै नमः ॐ वृत्तपीनपयोधरायै नमः ॐ अम्भायै नमः ॐ संहारमतन्यै नमः ॐ ॐडान्यै नमः ॐ सर्वमङ्गलायै नमः ॐ विष्णुसंसेवितायै नमः ॐ सिद्धायै नमः ॐ ब्रह्मान्य नमः ॐ सुरसेवितायै नमः ॐ परमानन्दधायै नमः ॐ शान्त्यै नमः ॐ परमानन्दरूपिण्यै नमः ॐ परमानन्दजनन्यै नमः ॐ परायै नमः ॐ आनन्दप्र आनन्दप्रधायिन्यै नमः ॐ परोपकारनिरताय नमः ॐ परमायै नमः ॐ भक्तवस्तलायै नमः ॐ पूर्णचन्द्राभवधनायै नमः ॐ पूर्णचन्द्रनिभांशुकायै नमः ॐ शुभलक्षणसम्पन्नाय नमः ॐ शुभानन्दगुणार्णवायै नमः ॐ शुभ सौभाग्यनिलयायै नमः ॐ शुभदायै नमः ॐ रतिप्रियायै नमः ॐ चण्डिकायै नमः ॐ चण्डमथन्यै नमः ॐ चण्डदर्पनिवारिण्यै नमः ॐ मार्ताण्डनयनायै नमः ॐ साध्वै नमः ॐ चन्द्राग्निनयनाय नमः ओं सत्य नम पुंडरीक पुंडरिकराय नम ओम पूर्णा नम ओम पुण्य धाई नम ओम पुण्य रूपिण्य नम ओं मायातीताय नम ओम श्रेष्ठ मयाय नम ओम श्रेष्ठ धर्माताय नम ओं ओम नम ओं संगररिताय नम ओं सृष्टि हेतव नम ॐ कपर्तिन्यै नमः ॐ वृषारूढायै नमः ॐ शूलहस्ताय नमः ॐ स्थितिसंहारकारिण्यै नमः ॐ मन्दस्मितायै नमः ॐ स्कन्दमात्रे नमः ॐ शुद्धचित्तायै नमः ॐ मुनिस्तुतायै नमः ॐ महाभगवत्यै नमः ॐ दक्षायै नमः ॐ दक्षाध्वरविनाशिन्यै नमः ॐ सर्वार्धदात्र्यै नमः ॐ सावित्र्यै नमः ॐ सदाशिवकुटुम्बिन्यै नमः ॐ नित्यसुन्दरा सुन्दरसर्वाङ्ग्यै नमः ॐ सच्चिदानन्दलक्षणायै नमः इति श्री अन्नपूर्णा अष्टोत्तरशतनामावळीः ॐ श्रीमात्रे नमः ॐ श्री अन्नपूर्णादेव्यै नमः